श्रोत्रं चक्षुस्पर्शनं च श्रोत्रं चक्षुस्पर्शनं च श्रोत्रं चक्षुस्पर्शनं च श्रोत्रं चक्षुस्पर्शनं च रसनं घ्राणमेव च रसनं घ्राणमेव च रसनं घ्राणमेव च रसनं घ्राणमेव च श्रोत्रं चक्षुस्पर्शनं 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 च रसनं घ्राणमेव च अधिष्ठाय मनश्चायम् अधिष्ठाय मनश्चायम् अधिष्ठाय मनश्चायम् अधिष्ठाय मनश्चायम् विषयानुपसेवते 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 अधिष्ठाय मनश्चायम् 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 विषयानुपसेवते अधिष्ठानमनश्चायम् विषयानुपसेवते श्रोत्रं चक्षुस्पर्शनं च रसनं घ्राणमेव च अधिष्ठाय मनश्चायम् विषयानुपसेवते श्रोत्रं चक्षुस्पर्शनं च रसनं घ्राणमेव च अधिष्ठाय मनश्चायम् विषयानुपसेवते श्रोत्रं चक्षुस्पर्शनं च रसनं घ्राणमेव च अधिष्ठाय मनश्चायम् विषयानुपसेवते